अंताय नमः कुप्याच नमः कुप्याच वाट्याच नमो विद्युत्या प्याच ताप्याच नमो मेध्याच विद्युत्याच नमो वास्याच वास्याच नमो वात्याच नमो वात्याच रेम्याच नमो वास्ताभ्याच वासुपाच नमः सौम्याच रुद्राच नमः ताम्राच वरुणाच नमः संगवे नमः संगवे पशुपताय नमः उग्राच भीमाच नमो उग्रवधाच दूरेवधाच नमो हन्ते जनीयसे च नमो वृक्षे हरके से भव नमः ताराय नमः संभवाय च मायो भवाय च नमः कंकराय नमस्कराय च नमः शिवाय च शिवधराय च नमः पार्व्याय च पार्व्याय च नमः पुत्राय ज्योत्राय च नमः तीर्थाय च कूल्याय च नमः तगव्याय च भेन्याय नमः दिगत्याय नमः दिगत्याय प्रभवाय च नमः किं पुंसुलाय च शरणाय च नमः कवयदने च नमः प्लवकाय च नारायणाय प्रथमाय च नमो वाज्याय च नमो वाज्याय च घोषाय नमः ताम्राय च गृहाय च नमो हृदयाय च निवेश्याय च नमः काष्ठाय च गृहस्थाय च नमः सूष्काय च नमः सूष्काय हरित्याय पगुंसुभ्याय च लोक्याय च उर्व्याय लोक्याय च नमः उर्याय च सूर्याय च नमः पाणाय च नमः पाणाय च परसदाय च नमः उदगुणमणाभिदिखे चातक दिखे च नमः इसके धन